पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननतिप्रदक्षिणसपर्या लोकनाकर्णने जिह्वाचित्तशिरो गृहस्तनयन श्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मुहुः मामेव मामेव चः गाम्भीर्यं परिखापदं घनधृतिः प्राकारमुद्यद्गुणस्तोमश्चाप्तबलम् घनेन्द्रियचयो द्वाराणि देहे स्थितः विद्यावस्तु समृद्धिरित्य किल सामग्री समेते सदा दुर्गातिप्रियदेवमामकमनो दुर्गे निवासं कुरु मा गच्छस्त्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादि कान्तारसीमान्तरे वर्तन्ते बहुशो मृगामदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि करलग्नमृगः करीन्द्रभङ्गो घनशार्दूलविखण्डनौस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतो भी। छन्दःशाखिशिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनी सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलं नित्यं शङ्करपादपद्मयुगलीनीडे विहारम गुरु हरिओ